ॐ नमो भगवते वासुदेवाय। ஓம் ஸ்ரீ கிருஷ்ணாய பரபிரம்மணே நமஹ. மூன்றாவது ஸ்கந்தம் 9வது அத்தியாயத்தில் உள்ள பிரம்மஸ்துதி. ஸ்லோகம் 1 முதல் 25 வரை. பிரம்மோவாச்ச ஞாதோऽसि मेद्य सुचिराननुदेह भाजां न ज्ञायते भगवतो गतिरित्यवद्यं नान्यत्वदस्ति भगवन्नपि तन्न शुद्धं मायागुणौ व्यतिकरात्यदुरुर्विभासि रूपं यदेतत् अवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजं यन्नाभिपद्मभवनातहमाविरासं नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चः पश्यामि विश्वसृजम् एकम् अविश्वमात्मन् भूतेन्द्रियात्मगमदस्त उपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेस्मनोदर्शितं त उपासकानां तस्मै नमो भगवते नु विधेम तुभ्यं यो नादृतो नरगवाग्भिरसत्प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति कर्णविवरैश्रुतिवातनीतं भक्त्या गृहीतचरणः परया च तेषां नापैशिनाथ हृदयाम्बुरुहात् स्वपुंसां तावद्भयं द्रविणगेह सुहृन्निमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेद्य सदवग्रह आर्तिमूलं यावन्न तेऽङ्घ्रिम् अभयं प्रवृणीतलोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनात् विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवाय धीनाः लोभाभिभूतमनसो अकुशलानि शश्वत् क्षुद्रुद्रिदादुभिरिमामुहुरर्ध्यमानाः शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मनवुरुक्रमसीदते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थ मायाबलं भगवतो जनईश पश्येत् तावन्न संसृतिरसौ प्रतिसंक्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था अह्न्यापृतार्थकरणानि निश्चयाना नानामनोरथधिया क्षणभग्ननिद्राः दैवाहतार्थरचनाऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितकृत्सरोज आसे श्रुतेक्षितपथो ननु नाथ पुंसां यद्यद्धियात उरुगाय विभावयन्ति तत्तद्बभुः प्रणयसे सदनुग्रहाय नातिप्रसीदति तथोपचितोपचारैः आराधितः सुरगणैर्हृदि बद्धकामैः यत्सर्वभूतदयया सत् अलभ्ययैको नानाजनेष्ववहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरध्वराध्यैः दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽपि तः कर्हिचिद्ध्रियते न यत्र शश्वत्स्वरूपमहसैव निपीतभेद मोहाय बोधदिशनाय नमः परस्मै
विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदं चक्रुमेश्वराय यस्यावतारगुणकर्मविडम्बनानि नामानि ये सुविगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतमृतं तमजं प्रपद्ये यो वा अहं च गिरिशश्च विभुः स्वयं च स्थित्युद्भवप्रलयहेतव आत्ममूलं भित्त्वा त्रिपाद्ववृद एक उरुप्ररोहस्तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यहमपि द्विपरार्धधिष्ण्यम् अध्यासितः सकललोकनमस्कृतं यत् तेपे तपो बहुसवो वरुरुत्समानस्तस्मै नमो भगवते अधिमकाय तुभ्यं तिर्यङ्मनुष्यविबुधादिषु जीवयोनिषु आत्मेच्छया आत्मकृतसेतुपरीप्सया यः रेमे निरस्तरतिरप्यवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जले हि कशिपुस्पर्शानुकूलां भीमोर्मिमालिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनादहमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थभवाय योग निद्रावसानविकसत्नलिनेक्षणाय सोऽयं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मेदृशमनुस्पृशताद्यताहं रक्ष्यामि पूर्ववदितं प्रणतप्रियोऽसौ एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतो युञ्जीत कर्मशमलं च यथा विजह्यां नाभिह्रदादिगसदोऽम्बसि यस्य पुंसो विज्ञानशक्तिरहमासनम् अनन्तशक्तेः रूपविचित्रमिदमस्य विवृण्वतो मे मारीरिशिष्टनिगमस्य गिराव विसर्गः सोऽसावदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादं माध्व्यागिरापनयदात् पुरुषः पुराणः इति श्रीब्रह्मस्तुतिः समाप्तं नारायणाखिलगुरो भगवन्नमस्ते।